येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता किरस्तां विमलैः शब्दवारिभिः क्रमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। धान्यानां भवने क्षेत्रे एकं क्षणं फस्ट् टेल् पञ्चमाध्याये द्वितीयपादः। ओ क्षम्यताम्। अथ पाणिनीयसूत्रपाठे पञ्चमाध्याये द्वितीयपादः। धान्यानां भवने क्षेत्रे शाल्योर्टक् यव यव यवक कष्टा यव यव कष कषष्टिकाद्यत् विभाषातिलभा विभाषातिलभा माशो मा बंगार अनुभ्यख सर्वचर्मण कृत ककक्नौ यथा मुख सम्मुखस्य दर्शन ककः तत्सर्वादेहे पत्यङ्घ कर्म पत्रपात्रं व्याप्नोति आप्नपदं प्राप्नोति अनुपद सर्वान् न्यायानयं बद्धा भक्षयति येषु परोवर परम्पर पुत्र पौत्र मनुभवति अवार पारात्यन्तानुकामं गामी समं विजायते अद्य श्री वीणा पष्टब्धे आगवीनः किञ्चित् अस्तु महोदय, धन्यवादः। अनुग्वलं गामि अध्वनो यत्खौ अभ्यमित्रा च पोष्टात् खं भूद पूर्वे कागघमः शालीन कौपीने अदृष्टा कार्ये योगो किञ्चित् अग्रे गच्छतु। व्रातेन जीवति। धन्यवादः महोदय। भरणीश्वरी भगिनी। नमस्ते महोदय। नमस्ते। व्रातेन जीवति साप्तपदीनं सख्यं हय्यं गवीं संज्ञायां ततस्य पाकमूले पिल्वादि कर्णादिभ्यः कुण्ड जाहचौ पक्षातिथिः तेन महोदय पक्षातिथिः एकं क्षणं भगिनि, पक्षातिथिः इति नास्ति, पक्षातिः तावदेव। पक्षातिः तेन वित्तिषुचनभौ विनञ्ज्भ्यां नानौज्ञौ न सह वेक्षालशङ्कटचौ सम्प्रोदश्च कटं अवाध कुटारच न ते नासिकाया संज्ञां तीटं नाटज व्रटचः। भरणीश्वरी भगिनी श्रूयते वा? हाँ yes I can hear. अत्र हाँ कटच् कटञ् इति नास्ति, च
Samprod. Katach. Okay, okay. Yes, yes. 29, no? Yes. Sampradoksha Katach. Samprodash. Samprodascha Katach. अवाद कुटारच्छ नते नासिकायां संज्ञायां टीटं नाटं ब्रटचः नेर्बिडंश बिरी सचौ इनंश पिटच्छि च उपाधिभ्यां त्यकन्नासन्नरूढयोः कर्मणि घटो छट तदस्य संजातं तारकादिभ्य इतच प्रमाणे द्वयः सचत् गङ्मात्रच्छः पुरुषहस्तिभ्यामञ्च यत्तदेतेभ्यः परिमाणे वतुप् किमितम्भ्याम् ओगहः किं संज्ञा परिमाणे ढति च संख्यायाम् अवयते तयप् द्वित्रिभ्यां तयस्या यज्वा उभा भगिनी अलम् धन्यवादः शांति भगिनी। नमस्कारः महोदय, श्रूयते वा? आं श्रूयते। 43-42 संख्याया अवयवे तयप् द्वित्रिभ्यां तयस्या यज्वा उपादुदात्तो नित्यं तदस्मिन्नधिकमिति दशान्ताडः शदन्तविंशतेश्च संख्याया गुणस्य निमाने मयट् तस्य पूरणे टट् डट् नान्ताद संख्यादेर्मट् थट् तट् चट् छन्दसि षट् कतिपय चतुरां थुक् बहुपूग गण संगस्य तितुक् पतोरितुक् द्वेस्तीयः त्रेस् संप्रसारणं च विंशत्यादिभ्यस्तमडन्यतरस्यां नित्यं शतादिमासार्ध मासा संवत्सराच्च षष्ट्यादेश्चा संख्यादेः मतौ च सूक्तसाम्नोः अध्यायानो वाकयोर्लुक् विमुक्तादिभ्यो गोषदादिभ्यो वुन् तत्र कुशलः पथः आकर्षादिभ्यः घन। धन्यवादः महोदय। श्यामला राजीव। नमस्ते महोदय। नमस्ते। विमुक्तादिभ्योन् कोशदादिभ्यो वुन् तत्र कुलशः पतः आकर्षादिभ्यः कन् धनहिरण्यात् कामे स्वाङ्गेभ्यः प्रसिते उदराट्ठगाद्यूने सस्येन परिजातः अंशं हारी तन्त्रादचिरापहृते ब्राह्मणकोष्णिके संज्ञायां शीतोष्णाभ्यां कारिणी अधिकम् अनुकाभिकः कामिता पार्श्वेनाभिकः कमिता अनुकाभिकः
कामिता कमिता ओ सॉरी क्षम्यतां महोदय अनुकाभिकाभिक कमिता एकं पार्श्वे एकं क्षणं हाँ, जस्ट सी देयर अनुकाभिकाभिकः कमिता अस्तु अनुकाभिकाभिकः कमिता सम्यक् वा कमिता अस्तु पार्श्वेनान् विच्छति अयक्षूलदण्डादिजनाभ्यां ठक्ठणौ तावत्तिथं ग्रहणमिति लुक्वा स एषां ग्रामणीः शृङ्खलमस्य बन्धनं करभे उत्क उन्मनाः कालप्रयोजना द्रोगे तदस्मिन्नन्नं प्राये संज्ञायाम् अलम् भगिनि अलम् भगिनि अस्तु अस्तु धन्यवादः महोदय धन्यवादः वेङ्कटरामन् महोदय नमस्ते महोदय अद्य नमस्ते अहम् अमरकोश पारायणपरीक्षा कृतवान् महोदय कृतवान् वा कृतवान् इदानीमेव ओके कुतः 82 सः तदस्मिन्ननं प्राये संज्ञायां तदस्मिन्नन्नं प्राये संज्ञायां कुल्माषात् श्रोत्रियं च छन्दोदीते श्राद्धमनने भुक्तविनिठनौ पूर्वादिनिः सपूर्वाच्च इष्टादिभ्यश्च छन्दसि परिणौ पर्यवस्थातरि अनुपद्यन् वेष्टा साक्षात् दृष्टरि संज्ञायां क्षेत्रीयच् परक्षेत्रे विकत्स्यः महोदय स्क्रीन् लिंगमिंद्र दृष्टमिंद्र सृष्टिमिंद्र जुष्टमिंद्र दत्तमिति वा तदस्यास्त्य स्मिन्निति मतु रसादिभ्यश्च प्राणिस्तादातो लजन्यातरस्याम् महोदय just a minute, sorry, my bad. I think we have completed only till 81, so it's not a आं महोदय 80 पर्यन्त 80 पर्यन्तं एव okay, we'll start from first. Venkataraman Modi, you can tell from the first sutra. Okay. धान्यानां भवने क्षेत्रे खञ्ज व्रीहि शाल्योर्धक यवकश्च तिष्खाद्यत् विभाषा तिलमाशो मा बङ्गानुभ्यः सर्वसर्मणकृत अकन्यौ यथा मुख सम्मुखस्य दर्शनकः तत्सर्वादे पत्यंगर्म पत्रपात्रं ज्ञानोति आप्रपदं प्राप्नोति महोदय स्क्रीन् जस्ट अनुपद सर्वान् नायानयं बद्ध्वा भक्षायति नेयेषु परोवर परम्पर पुत्र पौत्रम् अनुभवति आवार पारात्यन्ता नुकां दामि समां विजायते अद्यश्वीना
मष्टब्दे आगामीनः अनुज्वलांगामी अध्वनो यत्कौ अभ्यमित्राच्च च गोष्ठात् भूतपूर्वे स्क्रीन् महोदय अश्वस्यै कः गमः शीलानकौस्तु अश्वस्यै खा अश्वस्यै काः गमः कौपीने अदृष्टा कार्ययोः प्रातेन जीवति साप्तपदीनां सख्यम् साप्तपदीनं सख्यं हयं ददीनं संयायां तस्य पाकमूले पील्वादिकर्णादिभ्य पुनर्बजाहचौ अलम् महोदय। धन्यवादः महोदय। सुब्बराव महोदय। नमस्कार महोदय। नमस्ते। पक्षातिः तेन वित्तश्चुप्य च नपौ चुंचुप चणपौ चुंचुप चणपौ ओके सर। तेन वित्तचुंचुप चणपौ विनयभ्यां नानायं न सह वेश्यालाच्यङ्कटचौ सम्प्रोदस्य कटच अवात कुटारच न ते नासिकाया संज्ञायां टेटन् नाटन् ब्रटचः नेर्बिडच बिरीसचौ इनच ओके सर। इनच पिटच चिकचिचा उपाधिभ्यां चकन्नासन्नारूढयोः कर्मणि घटो टच तदस्य संजातं तारकादिभ्य इतच प्रमाणे द्वयसद्दघ्नैमात्रचः पुरुषहस्तिभ्यां मञ्च यद् तदेतेभ्यः परिमाणे वतुः किमिदम्भ्यां भोगः किमस्संख्या परिमाणे डति च संख्याया अवयवे तयपु द्वित्रिभ्यां तयस्या यज्वा उपादुदात्तो नित्यं तदस्मिन्नधिकमिति दशां ताड्डः। ओके सर। नमस्कार। लक्ष्मी भगिनी। हरि ओम् महोदय। हरि ओम्। कुतः 46 शतन्तविंशतेश्च संख्याया गुणस्य निमाने मयट् तस्य पूरणे डट् नान्तादसंख्यादेर्मट् यट् छन्दसि षट्कटिकतिपय चतुरान्तुक् बहुभूगगण संगस्य तितुक् वतोरितुक् द्वेष्टियः त्रे सम्प्रसारणञ्च विंशत्यादिभ्यस्तमडन्यतरस्याम् किञ्चित् उपरि कर्तुं शक्यते। नित्यं शतादिमासार्धमाससंवत्सराच्च षष्ट्यादेष्टासंख्यादेः मतौ च सूक्तसाम्नोः अज्ञायानुवाकयोर्लुक् विमुक्तादिभ्योऽण गोषदादिभ्यो उन तत्र कुशलः पतः आकर्षादिभ्यः घनहिरण्यात् कामे स्वाङ्गेभ्यः प्रसिते उदरात् पूंगोडी हरिहरन भगिनी। नमस्ते महोदय।
उदराट्टा उदरा उदरात् कात्यूने उदरात् उदरात् टकात् उदराट् टकात् यूने सस्येन परिजातः अंसंहारी दन्द्रादच्चिरा बहृते ब्राह्मणकोष्णिके संज्ञायां शीतोष्णाभ्यां कारिणी अतिखम् अनुकाबिका अनुकाबिकाभिकमिता पार्श्वनान्विच्छति अयशूलदण्डजिनाभ्यां टक्टज्ञौ तावतितं ग्रहणमिति लुक्वा स एषां ग्रामणिः शृङ्खलमस्य बन्धनं करभे उत्क उन्मनाः कालप्रयोजनात् रोगे अलं भगिनि तदस्मिन् अलं तावदेव धन्यवादः राघवेन्द्र महोदय नमस्ते। नमस्ते। धान्यानां भवने क्षेत्रे खञ् व्रीहिशाल्योर्ढक यवयवकषष्टिकाद्यत् विभाषातिलमाशोमा भङ्गाणुभ्यः सर्वचर्मणः कृतः फखञौ यथा सम्मुखस्य दर्शनः कः तत्सर्वादे पथ्यङ्गकर्मपत्रपात्रं व्याप्नोति आप्रपदं प्राप्नोति अनुपद सर्वान्नायानयं बद्धा भक्षयति न्येषु परोवर परम्पर पुत्र पौत्रमनुभवति अवारपारात्यन्तानुकामं गामी समां विजायते अध्यश्वीनावष्टब्धे आगवीनः अनुग्लवंगामी अध्यनो यत्खौ अभ्यमित्राच्छ च गोष्ठात् खञ्भूतपूर्वे गोष्ठात् खञ्भूतपूर्वे अश्वस्यैकाः गमः शालीनकौपीने अदृष्टा कार्ययोः व्रातेन जीवति साप्तपदीनं धन्यवादः। गीता कृष्णमूर्ति। हरि ओम महोदय। हरि कुतः महोदय? 21 21 तु हाँ 20 हाँ अस्तु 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 महोदय। श्रीगुरुभ्यो नमः। व्रातेन जीवति साप्तपदीनां साख्यं हैयङ्गवीनं संज्ञायां तस्य प्राकमूले पील्वादिकर्णीदिभ्यः कुणब्जाहचौ पील्वादिकर्णादिभ्यः कुणब्जाहचौ पक्षातिः तेन वित्तेश्चुप चणपौ करेक्ट चुंचुप चणपौ विनैभ्यां नानान्यौ न सह वेः शालच्छङ्कटचौ करेक्ट संप्रोदश्च कटच अवात् कुटारच्च न ते नासिकायाः संज्ञायां टीटङ्यायां टीटच नाटच भ्रटचः न ते नासिकायाः संज्ञायां नाटज भ्रटचः करेक्ट शुद्धं वा? शुद्धं ओके वेर इज दैट?
Where is it gone? Okay. Nate nasika. Okay. Nerbidabhi researcho correct. Inachpita inachpita chikachi inachpita chikachicha correct Bahude? उपाधिभ्यां त्यकन्नासन्नारूढयोः कर्मणि घटोटच तदस्य सञ्जातं तारकादिभ्य इतच प्रमाणे द्वयसज्ज सज् सज् द्वय सच दघ्रच मात्रचः द्वयसज् दघ्नं मात्रचः दघ्नं मात्रचः द्वय प्रमाणे द्वयसच दग्रच मात्रचः. How horrible I'm reading. Okay. Purushahastibhya. Where is that? Kutra gachati tat? Purushahastibhyamancha yat tadetebhyah tad yat tadetebhyah parimane vattup kimidam bhyam किमिदं भ्यां वो घः करेक्ट महोदय शुद्धं वा किमिद ओके किमक् संख्या परिमाणे डति च संख्याया अवयवे भगिनी अनमनं तयप गॉड ब्लेस पाणिनि नालिनी भगिनी and God bless you also. नालिनी भगिनी नमस्ते महोदय. नमस्ते. कुत्र प्रारम्भं करोतु. श्रूयते वा महोदय? श्रूयते. 41 एकचत्वारिंशत्तः किमक् संख्या परिमाणे इति रति च संख्याया अवयवे तयप् द्वित्रिभ्यां तयस्य अयच्छ वा उदात्थ नित्यं तदस्मिन् नदिकम् इति दशान्ताड्डः शदन्तविंशतेश्च संख्याया गुणस्य निमाने मयट् तस्य पूरणे दट् नानान्तात् नान्तादसंख्यादेर्मट् तट् सच् छन्दसि षट्कतिपय चतुरां तुक् बहुपुह गण संख्यस्य तितुक् वतोरितुक् द्वेस्तियः त्रेः संप्रसारणं च विंशद्यादिभ्यस्तमढन्यतरस्यां नित्यं शदे मास संवरश्च षष्ट्यादेश संख्यादेः मतौ च सुक्त साम्नोः अध्यायनुवाक योर्लुक् विमुक्तोदिभ्यः. धन्यवादः. धन्यवाद. हेमा भगिनी.
61 महोदय। Yes, ma'am. विमुक्तादिभ्योऽण् गोषदादिभ्यो वुन् तत्र कुशलः पतः आकर्षादिभ्यः कन् धनहिरण्यात् कामे स्वाङ्गेभ्यः प्रसिते उदर उदराट्टगाद्यूने सस्येन परिजातः अंसंहारी तन्त्रादचिरपहृते तन्त्रादचिरापहृते ब्राह्मणकोष्णिके संज्ञायां शीतोष्णाभ्यां कारिणी अधिकम् अनुकाबिकाभिः कमिता पार्श्वेनान्विच्छति अयः स्थूलदण्डाजिनाभ्यां तट्टणौ तावतितं ग्रहणमिति लुग्वा स एषां ग्रामणीः शृङ्गुलमस्य बन्धनं करभे बन्धनं करभे शृङ्खलमस्य बन्धनं करभे उत्क उन्मनाः। Thank you. धन्यवादः। With this, we'll end the practice session for today. We'll go to the teaching. येन धौतागिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानगम्भिन्नं तस्मै पाणिनये नमः। पञ्चमाध्याये द्वितीयः पादः वा? द्वितीयपादे प्रथमभागः तृतीयः पाठः। स्नेहः अस्ति वा? स्नेहः अस्ति वा? राम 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 महोदय, स्नेहः अस्मि अद्य। ओके आंटी। अथ पाणिनीयसूत्रपाठे पञ्चमाध्याये द्वितीयः पादः। महोदय स्क्रीन् शेर् नास्ति। पश्यते। अथ पाणिनीयसूत्रपाठे पञ्चमाध्याये द्वितीयः पादः। अथ पाणिनीयसूत्रपाठे पञ्चमाध्याये द्वितीयः पादः। धान्यानां भवने क्षेत्रे खै। धान्यानां भवने क्षेत्रे खै। धान्यानां भवने क्षेत्रे खै। व्रीहिशाल्योर्ढक्। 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 यवयवकषष्टिकाद्यत्। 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 विभाषातिलमाशो मा भङ्गाणुभ्यः। विभाषातिलमाशो मा भङ्गाणुभ्यः। विभाषातिलमाशो मा भङ्गाणुभ्यः। सर्वचर्मणः कृतः खखञौ। सर्वचर्मणः कृतः खखञौ। सर्वचर्मणः कृतः खखञौ। यथा मुखसम्मुखस्य दर्शनः खः। यथा मुखसम्मुखस्य दर्शनः खः। यथा मुखसम्मुखस्य दर्शनः खः। तत्सर्वादेः पथ्यङ्गकर्मपत्रपात्रं व्याप्नोति। तत्सर्वादेः पथ्यङ्गकर्मपत्रपात्रं व्याप्नोति। तत्सर्वादेः पथ्यङ्गकर्मपत्रपात्रं व्याप्नोति। आप्रपदं प्राप्नोति। आप्रपदं प्राप्नोति। आप्रपदं प्राप्नोति। अनुपदसर्वान्नायानयं बद्धा भक्षयति नेयेषु। अनुपदसर्वान्नायानयं बद्धा भक्षयति नेयेषु। अनुपदसर्वान्नायानयं बद्धा भक्षयति नेयेषु।
परोवर परम्पर पुत्र पौत्रमनुभवति परोवर परम्पर पुत्रपौत्रमनुभवति परोवर परम्पर पुत्रपौत्रमनुभवति अवार पारात्यन्तानुकामङ्गामी अवारपारात्यन्तानुकामङ्गामी अवारपारात्यन्तानुकामङ्गामी समां समाविजायते समां समां विजायते समां समां विजायते अद्यश्वीनावष्टब्धे अद्यश्विनावष्टब्धे अद्यश्विनावष्टब्धे आगवीनः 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 अनुग्वलङ्गामी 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 अध्वनो यत्खौ अध्वनो यत्खौ अध्वनो यत्खौ अभ्यमित्राच्छ च अभ्यमित्राच्छ च अभ्यमित्राच्छ च गोष्ठात् खै भूतपूर्वे गोष्ठात् खञ्भूतपूर्वे गोष्ठात् खञ्भूतपूर्वे अश्वस्यैकाः गमः अश्वस्यैकाः गमः अश्वस्यैकाः गमः शालीनकौपीने अधृष्टाकार्ययोः शालीनकौपीने अधृष्टाकार्ययोः शालीनकौपीने कार्ययोः व्रातेन जीवति व्रातेन जीवति व्रातेन जीवति साप्तपदीनं सख्यं सप्तपदीनं सख्यं साप्तपदीनं साप्तपदीनं सख्यं साप्तपदीनं सख्यं हय्यङ्गवीनं संज्ञायाम् हय्यङ्गवीनं संज्ञायां हय्यङ्गवीनं संज्ञायां तस्य पाकमूले पील्वादिकर्णादिभ्यः कुणब्जाहचौ तस्य पाकमूले पील्वादिकर्णादिभ्यः कुणब्जाहचौ तस्य पाकमूले पील्वादिकर्णादिभ्यः कुणब्जाहचौ पक्षात्तिः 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 तेन वित्तश्चुञ्चुप्चणपौ तेन वित्तश्चुञ्चुप्चणपौ तेन वित्तश्चुञ्चुप्चणपौ विनैभ्यां नानौ न सह विनन्भ्यां नानान्यौनसः विनन्भ्यां नानान्यौनसः वेश्शालच्छङ्कटचौ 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 सम्प्रोदश्च कटच् सम्प्रोदश्च कटच सम्प्रोदश्च कटच अवात्कुटारच्च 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 न ते नासिकायाः संज्ञायां टीटैनाटच् भ्रटचः न ते नासिकायाः संज्ञायां टीटन्नाटज्भ्रटचः न ते नासिकायाः संज्ञायां टीटन्नाटज्भ्रटचः नेर्बिडज्बिरीसचौ निर्बिडच्बिरीसचौ निर्बिडच्बिरीसचौ इनच् पिटच्चिकचिच इनच्पिटच्चिकचिच इनच्पिटच्चिकचिच उपाधिभ्यान्त्यकन्नासन्नारूढयोः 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 कर्मणि घटोठच् कर्मणि घटोठच कर्मणि घटोठच धन्यवादः विहान् अस्ति वा राम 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 सरस्वती तदस्य सञ्जातं तारकादिभ्य इतच तदस्य सञ्जातं तारकादिभ्य इतच तदस्य सञ्जातं तारकादिभ्य इतच प्रमाणे द्वयसद्दघ्नैमात्रचः प्रमाणे द्वयसद्दघ्निमात्रचः
प्रमाणे द्वयसच् दघ्नन्मात्र चः पुरुषहस्तिभ्यामञ्च पुरुषहस्तिभ्यामञ्च यत्तदेतेभ्यः परिमाणे वतुप् यत्तदेतेभ्यः परिमाणे वतुप् किमिदं भ्यां वोघः किमिदं भ्यां वोघः किमः संख्या परिमाणे डति च किमः संख्या परिमाणे च संख्याया अवयवे तयप् संख्याया अवयवे तयप् द्वित्रिभ्यां तयस्या यज्वा द्वित्रिभ्यां तयस्या यज्वा उभादुदात्तो नित्यम् उभादुदात्तो नित्यम् तदस्मिन्नधिकमिति दशान्ताड्डः तदस्मिन्नधिकमिति दशान्ताड्डः शदन्तविंशतेश्च शदन्तविंशतेश्च संख्याया गुणस्य निमाने मयट् संख्याया गुणस्य निमाने मयट् थट् छन्दसि तस्य पूरणे तस्य पूरणे डट् थट् छन्दसि थट् च छन्दसि नान्ता ಒಂದಿದ್ಯಾ हाँ सर नान्ताद संख्यादेर्मट् थट् च छन्दसि थट् च छन्दसि षट् कतिपय चतुरान्थुक् षट् कतिपय चतुरान्थुक् बहुपूगगणसङ्घस्य तिथुक् बहुपूगगणसङ्घस्य तिथुक् वतोरिथुक् द्वेस्तीयः त्रेः सम्प्रसारणञ्च विंशत्यादिभ्यस्तमडन्यतरस्याम् नित्यं शतादिमासार्धमाससंवत्सराच्च नित्यं शतादिमासार्धमाससंवत्सराच्च षष्ट्यादेश्चासङ्ख्यादेः षष्ट्यादेश्चासङ्ख्यादेः मतौच्छः सूक्तसाम्नोः मतौच्छः अध्यायानुवाकयोर्लुक् अध्यायानुवाकयोर्लुक् विभक्तादिभ्योऽण् विमुक्तादिभ्योऽण् गोषदादिभ्योऽवुन् तत्र कुशलः पथः आकर्षादिभ्यः कन् धनहिरण्यात् कामे
स्वाङ्गेभ्यः प्रसितेः स्वाङ्गेभ्यः प्रसिते स्वाङ्गेभ्यः प्रसिते उदराट्ठगाद्यूने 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 सस्येन परिजातः सस्येन परिजातः सस्येन परिजातः अंशंहारी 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 तन्त्रादचिरापहृते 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 ब्राह्मणकोष्णिके संज्ञायाम् ब्राह्मणकोष्णिके संज्ञायां ब्राह्मणकोष्णिके संज्ञायां शीतोष्णाभ्यङ्कारिणि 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 अधिकम् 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 धन्यवादाः येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः लोकात् समस्तात् सुखिनो भवन्तु सर्वेभ्यः नमस्काराः राम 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 पुनः श्वः मिलामः